month I'm 4 years old. I am going to chant some Bhagavad Gita slokas. Om Adapradamojayaha Arjuna Visata Yogaha Om Dhritarashtra Uvacha Dharma Kshetre Kurukshetre Samaveta Yutsamaha Mamaka Pandavaschaiva Kim Akurumata Sanjaya. Start. Dushtva tu pandavanikam yudam duryodhanastada acharyam upasangamya raja vachanam abravit om pasyetam panduputranam acharyam mahatim chamum yudam drupada putrena tavasisyena dhimatam ओम अत्र सूरामहे स्वासा भीमार्जुन समायुति युदानो विरातत्य द्रुपदच्च महारदः ओम दुस्तकेतुः चेकितानः काशीराजच्च वीर्यवान् कुरुजित् कुन्तिभोजच्च सैब्जच्च नरपुङ्गवा ओम युदामन्युच्च विक्रांतः वत्तिमौजाच्च वीर्यवान् सौभद्रो द्रौपदीयाज सर्वयेय महारदाः अस्माकन्तु विशिष्टाये तान्निबोध विचोत्तमान् नायका मम सैन्यस्य संव्यात्तं तान् ब्रवीमिते भवान् भीष्म च कर्ण च कृपच्च समतेञ्जयः अश्वद्धाम विकर्णच्च सौमदत्तैव च अन्ये च बहवः सूराः मदत्ते तत्तज्जीविताः नानाशस्त्र प्रहरणाः सर्वे युद्धविशारदाः ॐ अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिरमेदेशां बलं भीमाभिरक्षितम् अयुनेषु स सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षिन्तु भवन्तः सर्व एव हि तस्य सञ्जन यन्हर्षं कुरुरुद्धपितामहः सिंहदादं विनज्योच्चैः सिंहं दद्मौ प्रतापवान् ॐ अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां निच्छाभियुक्तानां योगक्षेमं वहाम्यहम् ब्रह्मार्पणं ब्रह्मभिः ब्रह्मप्नौ ब्रह्मणा हुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युद्धानमधर्मस्य तदात्मानं सृजाम्यहम् योगेश्वरो कृष्णो यत्र पार्थो धनुद्धरः तत्र श्रीविदयो बुधिः ध्रुवानीतिर्मतिर्मम